भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में आपने प्रथम, द्वितीय, तृतीय आदि क्रमवाचक शब्दों के बारे में जानकारी प्राप्त किया। इस पाठ में उनका पुनरावर्तन करेंगे और उनके बारे में थोड़ा और जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा अभ्यासं कुर्वतां भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं प्रथमं, द्वितीयं, तृतीयम् इत्यादि रूपाणाम् अभ्यासं कृतवन्तः। पुल्लिङ्गे प्रथमः, द्वितीयः, तृतीयः इत्यादि रूपाणि भवन्ति। इदानीं वयं तेषां पुनस्मारणं कुर्मः। एतदेकं पुस्तकं। पुस्तकस्य नाम किम्? उत्तमम्। अत्र बहूनि गीतानि लिखितानि सन्ति। एतेषाम् आधारेण वयम् एकं लघु अभ्यासं कुर्मः। प्रथमं गीतम् अस्ति नमो भगवती। भवन्तः वाक्यानि वदन्तु। शूरा वयम्। द्वितीयं गीतम् अस्ति। जयतु संस्कृतम्। तृतीयं गीतम् अस्ति। जागृहि जागृहि। चतुर्थं गीतम् अस्ति। मनसा सततम्। पञ्चमं गीतम् अस्ति। जयतु जननी। षष्ठगीतम् अस्ति। भारत धरणी। सप्तमं गीतम् अस्ति। संस्कृत चमूः। अष्टमं गीतम् अस्ति। इदानीं वयं प्रथमः, द्वितीयः इत्यादि पुल्लिङ्गरूपाणाम् अभ्यासं कुर्मः। अत्र एकः अभ्यासः अस्ति। उदाहरणार्थं रविवासरे प्रथमः दिनाङ्कः। रविवासरे कः दिनाङ्कः? सोमवासरे द्वितीयः दिनाङ्कः। उत्तमम्। मङ्गलवासरे तृतीयः दिनाङ्कः। बुधवासरे चतुर्थः दिनाङ्कः। गुरुवासरे पञ्चमः दिनाङ्कः। शुक्रवासरे षष्ठः दिनाङ्कः। शनिवासरे सप्तमः दिनाङ्कः। रविवासरे अष्टमः दिनाङ्कः। मङ्गलवासरे दशमः दिनाङ्कः। इदानीम् एकम् अभ्यासं कुर्मः। अस्य पुस्तकस्य नाम किम्? पुस्तकस्य नाम वाक्यविस्तरः। उत्तमम्। पुस्तकं बहु सुन्दरमस्ति। चतुर्वर्णयुतं पुस्तकमस्ति। अत्र पाठस्य अनुक्रमणिका अस्ति। बहवः पाठाः सन्ति, तेषाम् अनुक्रमणिका अस्ति। प्रथमपाठः, द्वितीयः पाठः इत्यादि। एतेषाम् आधारेण वयम् एकम् अभ्यासं कुर्मः। प्रथमः पाठः मम गृहम्। उत्तमः छात्रः। वदन्तु।
द्वितीयः पाठः उत्तमम् वर्षाकालः वर्षाकालः तृतीयः पाठः मथुरायात्रा मथुरायात्रा चतुर्थः पाठः मम दिनचर्या मम दिनचर्या पञ्चमः पाठः विद्यालयः विद्यालयः षष्ठः पाठः उपदेशः उपदेशः सप्तमः पाठः राणाप्रतापः राणाप्रतापः अष्टमः पाठः इदानीं वयम् एकं नूतनम् अंशं जानीमः। भवत्याः नाम किम्? मम नाम तेजस्विनी। मम नाम अनुषा। मम नाम दीपा। मम नाम पूर्विता। मम नाम जयश्री। मम नाम अर्पिता। मम नाम मंजुप्रिया। मम नाम स्वप्ना। मम नाम पुष्पा। मम नाम रक्षिता। उत्तमम्। इदानीं संख्यां वदन्तु। 1 2 3 4 5 6 7 8 9 10 प्रथमा बालिका तेजस्विनी। प्रथमा बालिका तेजस्विनी। प्रथमा बालिका का? प्रथमा बालिका तेजस्विनी। मम नाम अनुषा। अनुषा द्वितीया बालिका। मम नाम दीपा। दीपा तृतीया बालिका। पूर्विता कतमा बालिका? पूर्विता चतुर्थी बालिका। मंजुप्रिया कतमा बालिका? मंजुप्रिया पंचमी बालिका। मम नाम अर्पिता। अर्पिता षष्ठी बालिका। मम नाम जयश्री। जयश्री सप्तमी बालिका। मम नाम स्वप्ना। स्वप्ना अष्टमी बालिका। मम नाम पुष्पा। पुष्पा नवमी बालिका। मम नाम रक्षिता। रक्षिता दशमी बालिका। अधुना एकम् अभ्यासं कुर्मः। अत्र संगीतस्पर्धायाः परिणामः घोषितः अस्ति। संगीतस्पर्धायाः परिणामः अत्र घोषितः अस्ति। कनकलता प्रथमा। प्रथमा का? कनकलता प्रथमा। सुषमा। सुषमा द्वितीया। नलिनी। नलिनी तृतीया। माधुरी। माधुरी चतुर्थी। प्रियांका। प्रियांका पंचमी। मंजूषा। मंजूषा षष्ठी। इदानीम् अन्यमेकं नूतनम् अभ्यासं कुर्मः। अत्र एकः अभ्यासः अस्ति। सोमवासरे प्रथमा तिथिः। सोमवासरे प्रथमा तिथिः तर्हि मंगलवासरे का तिथिः? द्वितीया तिथिः। बुधवासरे तृतीया तिथिः। गुरुवासरे चतुर्थी तिथिः। शुक्रवासरे पंचमी तिथिः। शुक्रवासरे पंचमी तिथिः। बुधवासरे का तिथिः? बुधवासरे तृतीया तिथिः। शनिवासरे षष्ठी तिथिः। भानुवासरे सप्तमी तिथिः। सोमवासरे अष्टमी तिथिः। शुक्रवासरे का तिथिः? शुक्रवासरे पंचमी तिथिः। मंगलवासरे नवमी तिथिः। बुधवासरे दशमी तिथिः। गुरुवासरे एकादशी तिथिः। शुक्रवासरे द्वादशी तिथिः। शुक्रवासरे द्वादशी तिथिः। मंगलवासरे का तिथिः? मंगलवासरे नवमी तिथिः। उत्तमम्। शनिवासरे त्रयोदशी तिथिः। भानुवासरे चतुर्दशी तिथिः।
भवती वदतु सोमवासरे का तिथिः? सोमवासरे अष्टमी तिथिः। भवती वदतु बुधवासरे का तिथिः? बुधवासरे तृतीया तिथिः। मंगलवासरे द्वितीया तिथिः। भवान् वदतु शनिवासरे का तिथिः? शनिवासरे षष्ठी तिथिः। अब आप जान गए होंगे कि क्रमवाचक शब्दों में स्त्रीलिंग रूप प्रथमा, द्वितीया, तृतीया ऐसे होते हैं, लेकिन चतुर्थ शब्द के बाद सभी रूप ईकारांत होते हैं, जैसे चतुर्थी, पंचमी, षष्ठी, सप्तमी आदि। इदानीं वयम् एकम् अभ्यासं कुर्मः। यथा रामायणं प्रथमं काव्यं। रामायणं प्रथमं काव्यं। श्रीरामचन्द्रः दशरथस्य प्रथमः पुत्रः। श्रीरामचन्द्रः दशरथस्य प्रथमः पुत्रः। आर्यभटः भारतस्य प्रथमः उपग्रहः। आर्यभटः भारतस्य प्रथमः उपग्रहः। कैकेयी दशरथस्य तृतीया पत्नी। कैकेयी दशरथस्य तृतीया पत्नी। इंदिरा गांधी भारतस्य सप्तमी प्रधानमन्त्रिणी। इंदिरा गांधी भारतस्य सप्तमी प्रधानमन्त्रिणी। इदानीं भवन्तः एकैकं वाक्यं रचयन्ति? अस्तु, कृपया वदतु। लाल बहादुर शास्त्री भारतस्य द्वितीयः प्रधानमन्त्री। शिवस्य तृतीयं नेत्रमपि अस्ति। एस्.एम्. कृष्ण कर्णाटकस्य प्रथमः उपमुख्यमन्त्री। राजेन्द्र प्रसादः भारतस्य प्रथमः राष्ट्रपतिः। गणेशः शिवस्य प्रथमः पुत्रः। दुर्योधनः धृतराष्ट्रस्य प्रथमः पुत्रः। युधिष्ठिरः पाण्डुमहाराजस्य प्रथमः पुत्रः। परीक्षायाम् अष्टमः पाठः नास्ति। भारतदेशः हाकी क्रीडायां प्रथमं स्थानम् अलभत। अष्टमकक्षे रामायणकथा दशमः पाठः अस्ति। अष्टमकक्षायां रामायणकथा दशमः पाठः अस्ति। उत्तमम्। भवती वदति वा? अर्जुनस्य प्रथमा पत्नी द्रौपदी। हिडिम्बा भीमस्य प्रथमा पत्नी। कल्पना चावला भारतस्य प्रथमा गगनयात्रिणी। पंडिता क्षमाराव शंकरपाण्डुरङ्गस्य चतुर्थी पुत्री। शंकराचार्यः आर्याम्बायाः प्रथमः पुत्रः। अहं विद्यालये प्रथमा। अहं विद्यालये प्रथमा अस्मि। अहं विद्यालये प्रथमा अस्मि। इंदिरा गांधी भारतदेशस्य प्रथमा महिला प्रधानमन्त्रिणी। अंबेडकर महोदयः रामजी सत्पालस्य चतुर्दशः पुत्रः। सी.आर्. चन्द्रशेखर महोदयः कल्याणनगरस्य प्रथमः विख्यातः मनश्शास्त्रज्ञः। चतुरङ्गक्रीडायां विश्वनाथन् आनन्दः प्रथमः। अहं मम मातुः पंचमः पुत्रः। अहं मम मातुः पंचमः पुत्रः। श्रीरामचन्द्रः दशरथस्य प्रथमः पुत्रः। भवान् कतमः पुत्रः? अहं द्वितीयः पुत्रः। भवती कतमा पुत्री? अहं द्वितीया पुत्री। उत्तमम्। भवती कतमा पुत्री? अहं प्रथमा पुत्री। भवान् कतमः पुत्रः? अहं तृतीयः पुत्रः। उत्तमम्। वयम् इदानीम् एकम् अभ्यासं कुर्मः। अहं शब्दान् वदामि, भवन्तः प्रथमः, प्रथमा, प्रथमम् एतेषु योग्यं रूपं योजयन्तु। उदाहरणार्थं बालकः, प्रथमः बालकः। स्नेहितः, भवान् वदतु। प्रथमः स्नेहितः। सखी, प्रथमा सखी। पुत्रः, प्रथमः पुत्रः। पुत्री,
प्रथमा पुत्री। इदानीं भवन्तः योग्यं रूपं योजयित्वा वाक्यानि रचयन्तु। स्नेहितः, पुत्रः, पुत्री, मार्गः, उपमार्गः, नगरं, गृहं। अब आप एक गणेश स्तुति सुनिए जिसमें प्रथम से 12 तक क्रमवाचक शब्दों का प्रयोग किया गया है। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुष्कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तथाष्टमं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो सर्वसिद्धिकरं प्रभो। इदानीं वयम् एकं सुभाषितं शृण्मः। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाः परोपकाराय सतां विभूतयः। पिबन्ति नद्यः स्वयमेव नाम्भः स्वयं न खादन्ति फलानि वृक्षाः नादन्ति सस्यं खलु वारिवाः परोपकाराय सतां विभूतयः परोपकाराय सतां विभूतयः परोपकाराय सतां विभूतयः। सुभाषितस्य अर्थः एवमस्ति। नद्यः जलं न पिबन्ति अन्येभ्यः यच्छन्ति। एवमेव वृक्षाः फलं न खादन्ति परेषां निमित्तमेव ददति। मेघाः वर्षन्ति तेन सस्यानि वर्धन्ते परन्तु मेघाः स्वयं सस्यानि न खादन्ति। एवमेव सज्जनाः परोपकारं कुर्वन्ति स्वनिमित्तं ते किमपि न रक्षन्ति अन्येषां निमित्तमेव सज्जनाः परोपकारं कुर्वन्ति। सुभाषित का अर्थ, नदियों में पानी बहता है लेकिन नदियां खुद जल नहीं पीते हैं। वृक्षों में फल होते हैं लेकिन पेड़ खुद फल नहीं खाते हैं। मेघ जल बरसाता है उससे सस्य समृद्धि होती है लेकिन बादल वह सस्य नहीं खाता है। ऐसे ही
सत्पुरुषों की सारी संपत्ति परोपकार के लिए ही होती है। इदानीम् एकां कथां शृण्मः। पुरा दुर्गादासः इति कश्चन महाराजः महाराष्ट्रराज्ये आसीत्। सः अत्यन्त शूरः राजा आसीत्। तस्य दर्शनेन मोगल् जनाः भीताः भवन्ति स्म। अतः ते एकवारं चिन्तितवन्तः तस्य मारणं करणीयम् इति। भिन्न भिन्न उपायान् चिन्तितवन्तः तस्य मारणाय, परन्तु राजा तान् सर्वान् उपायान् कथञ्चित् निराकृतवान्। एकदा राज्ञः मनसि विचारः आगतः, मया इतः तीर्थयात्रानिमित्तं रामेश्वरं गन्तव्यम् इति। एकस्मिन् दिने महाराजः तीर्थयात्रानिमित्तं प्रस्थानं करोति। बहुदूरगमनानन्तरम् एकं मराठाराज्यस्य एकं नगरं प्रविशति। तत्र एकः राजा आसीत्, तस्य गृहं गच्छति। तदा महाराजः अस्य स्वागतं करोति। अतिथिः आगतवान्, तस्य महान् सन्तोषः भवति। सः बहु श्रान्तः आसीत्, बहूनि दिनानि यावत् बहु अटितवान् आसीत्। अतः भोजनादिकं समाप्य विश्रान्तिं स्वीकृतवान्। पूर्वं पृष्टवान्, भवान् कः इत्यादि। सः उक्तवान्, अहं दुर्गादासः इति, बहुदूरतः आगतवान् अस्मि इति। सः महाराजः जानाति स्म दुर्गादासः यवनानां विरोधी शत्रुः इति। एषः महाराजा यवनानां मित्रम् आसीत्। अतः सः पत्नीम् आह्वयति, भोः आगच्छतु, अस्माकं गृहं प्रति भाग्यलक्ष्मी एव आगता अस्ति। तदा पत्नी पृच्छति, किं भवान् किं वदति? तदा सः वदति, अस्माकं गृहम् आगतः महाराजः अस्माकं शत्रुः, तस्य मारणं कर्तुम् इदानीम् उत्तमः समयः अस्ति, अस्माकम् उत्तमः अवकाशः प्राप्तः अस्ति। अतः तं वयं मारयामः। तदा पत्नी वदति, किमर्थं? सः वदति, सः अस्माकं शत्रुः अस्ति। यदि तस्य मारणं कुर्मः, प्रभूतं धनं वयं प्राप्तुं शक्नुमः। तेन धनेन वयम् आनन्देन जीवनं कर्तुं शक्नुमः इति महाराजः वदति। तदा पत्नी वदति, किं भवान् धूर्तचिन्तनं करोति? सः राष्ट्रस्य नायकः अस्ति, शूरः अस्ति, राष्ट्ररक्षणकार्यं कुर्वन् अस्ति। तस्य विषये एतादृश धूर्तचिन्तनं भवतः, एतत् अनुचितम् इति पत्नी महाराजं निवेदयति। परन्तु महाराजः न शृणोति। स्वगृहम् आगतं महाराजं हन्तुम् अयं मराठानायकः स्वखड्गं स्वीकृतवान्। स्वीकृत्य तस्य समीपं गन्तुम् उद्युक्तः। तदा पत्नी तं निवारयति, भोः न मारयतु तम् इति। परन्तु सः न शृणोति। तदा पत्नी एव स्वयं तस्य हस्तात् खड्गं स्वीकृत्य स्वस्य उरसः छेदनं करोति, अधः पतति। वदति, नीच, भवान् एतादृश महन्तं मारयितुम् उद्युक्तः। भवान् एतादृश महापुरुषं मारयति खलु? तदा सः वदति, न, मया अनुचितं कार्यं कृतम् इति। तदा सा वदति, अस्माकं मराठा समाजस्य अयम् अपमानकरः विषयः। तादृशं राष्ट्रपुरुषं भवान् मारयितुम् उद्युक्तः इति सा स्वपतिं निवेदयति। तत्पश्चात् सा वीरवनिता स्वप्राणान् त्यजति। मराठा नायकः
दुःखेन महाराजम् उत्थापयति। उत्थितः महाराजः पश्यति, एषा वीरवनिता स्वप्राणान् त्यक्तवती अस्ति। पृच्छति किं जातं? तदा अयं मराठानायकः वदति, मम अनुचितकार्येण सा स्वप्राणान् त्यक्तवती। अहं भवन्तं मारयितुम् इष्टवान्, भवान् अस्माकं शत्रुः इति मत्वा, परन्तु मम इदानीं बुद्धिः प्राप्ता अस्ति। भवान् कृपया मां क्षम्यतु। अहमपि स्वप्राणान् राष्ट्रनायकाय ददामि इति उक्त्वा सः अपि स्वस्य प्राणान् त्यक्तवान्। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ यह पाठ समाप्त होता है। अगले पाठ में फिर मिलेंगे। तब तक के लिए धन्यवाद।